गंगातरंगरमणीयजटाकलापं गौरीनिरन्तरविभूषितवामभागं नारायणप्रियमनङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं वाराणसीपुरपतिं भज विश्वनाथं। भवतां समेषां पुनः अस्मिन् प्रकल्पे हार्दं स्वागतं व्याह्रियते मया। भवन्तः जानन्त्येव अस्माभिः केन्द्रीयसंस्कृतविश्वविद्यालयस्य शिक्षाशास्त्रीति पाठ्यक्रमस्य अध्ययनं क्रियते। अत्र अद्य वयं पठिष्यामः दर्शनसमाजशास्त्रयोः परिप्रेक्ष्ये शिक्षा इति प्रश्नपत्रस्य नाम वर्तते। अत्र शिक्षायाः विषये विस्तृता चर्चा वर्तते। इतः पूर्वं वयं भाषाशिक्षा इति पठितवन्तः। अद्य शिक्षाया विषये वयं पठिष्यामः। तर्हि शिक्षा इत्युक्ते किं? शिक्षा नाम का इति जिज्ञासा उत्पद्यते। विद्यालये प्रदीयमाना एव शिक्षा भवति वा, उत पुस्तकेषु या वर्तते यद् लिखितमस्ति अक्षराणां ज्ञानं वा केवलं शिक्षा वा इति अत्र वयं विचारं कुर्मः का नाम शिक्षा इति। तर्हि पश्यन्तु, विश्वेस्मिन् सर्वेषु प्राणिषु मनुष्यः श्रेष्ठः भवति, शिक्षया एव तस्य श्रेष्ठता भवति। शिक्षायाः मानवजीवने अतीव महत्त्वं वर्तते। पश्यन्तु, मनुष्यस्य विशेषता, मनुष्ये वा विशेषता तदैव आगच्छति यदा सः शिक्षितः भवति। सा व्यवहारं सम्यक् जानाति, कुत्र किं करणीयं, किन्न वक्तव्यम् इत्यादिकं। तो शिक्षाया विषये शिक्षाया महत्त्वं शिक्षा कामधेनुवत् अस्ति इति अस्मिन् श्लोके वर्णितमस्ति। पश्यन्तु, सत्याचार विचार शिक्षणपरा सर्वाङ्गीमुन्नतिं छात्राणां विदधत् विवेक विनय आचार प्रचारैकधीः चारित्र्योन्नति साधिका गुणगणैः सारल्य संसाधिका लोकेषु प्रचरेत् शिष्यजनिदा शिक्षा सदा कामधुक् इति अत्र वर्णितमस्ति। सत्य इत्यस्य शिक्षा, आचारस्य शिक्षा, विचाराणां शिक्षा इत्यादिकं। शिक्षा इत्युक्ते अस्माकं मानवस्य, व्यक्तेः, जनस्य वा किं सर्वाङ्गीणविकासः शिक्षया एव जायते। अस्तु, तर्हि अद्य पुनः शिक्षायाः अर्थः। अस्माभिः चतुर्धा विभक्तः शिक्षायाः अर्थः। शिक्षायाः शाब्दिकार्थः, शिक्षायाः संकुचितार्थः, शिक्षायाः व्यापकार्थः, शिक्षायाः विश्लेषणार्थः इत्यादिकं चतुर्धा विभक्त्य वयं शिक्षायाः अर्थं पश्यामः। आगच्छन्तु। तो दोस्तों, हिंदी का भी हम थोड़ा थोड़ा प्रयोग करेंगे कुछ विचार व्यक्त करने के लिए, भाव स्पष्ट करने के लिए। तो शिक्षायाः शाब्दिकार्थः शिक्षविद्योपादाने इत्यस्मात् धातोः गुरोश्चहला इति सूत्रेण आप्रत्यये सति अजायतष्टाप् अनेन टापि कृते शिक्षा शब्दः सिद्ध्यति। अस्तु, शिक्षा शब्देन प्रमुखतया विद्याग्रहणमेव ध्वन्यते। शिक्षा इत्युक्ते शिक्षा अत्र विद्याग्रहणं, यत् वयं विद्यालये गत्वा पठामः तत् सामान्यरूपेण अत्र वयम् एवं वक्तुं शक्नुमः विद्या नाम इति। अस्तु, शिक्षा विद्या इति पर्यायवाचिनौ शब्दौ। अस्तु, आङ्ग्लभाषायां शिक्षाया कृते एजुकेशन् इति अभिधीयते, इति नाम्ना शिक्षा शब्दः अभिधीयते। तथा च एजुकेशन् इति शब्दः लेटिन् भाषायाः एजुकेट् और एजुसेर् इति पदत्रयस्याधारेण उत्पन्नः भवति इति शिक्षाशास्त्रिणाम् अभिमतम् अस्ति। एजुकेशन् इति शब्दस्य उत्पत्तिः तस्मात् भाषायाः, लेटिन् भाषायाः। अस्तु, अनन्तरम् अस्ति शिक्षाया व्यापकार्थः। व्यापकार्थं शिक्षायाः अत्र वयं पश्यामः, केवलं शिक्षा एका विद्यालये पठित्वा वा विद्यालये यत् कुर्मः, या क्रियाः कुर्मः सा एव शिक्षा इति न। अत्र पश्यन्तु, शिक्षाया व्यापकार्थः। वयं यत्र कुत्रापि गच्छामः, आपणे वा यात्रादिषु वा
यत्र कुत्रापि भ्रमणं कृत्वा वयं किमपि किमपि शिक्षां स्वीकुर्मः। अस्तु, अत्र तदेव लिखितमस्ति, शिक्षा नाम आजीवनं प्रचल्यमाना काचित् गतिशीला प्रक्रिया इति स्वीकर्तव्यः। शिक्षा गतिशीला प्रक्रिया अस्ति, सा कदापि न तिष्ठति, निरन्तर प्रचाल्यमाना। यथा नदी वहति किल, तथैव शिक्षा अपि सर्वदा गतिशीला एव भवति, कदापि न तिष्ठति। आजीवनं यदा शिशोः वा जन्म भवति तदारभ्य किं मृत्युपर्यन्तं वयं किमपि किमपि स्वस्मिन् परिवर्तनं कुर्मः, सा एव शिक्षा इत्यपि वक्तुं शक्यते। शिक्षा नाम आजीवनं प्रचल्यमाना काचित् गतिशीला प्रक्रिया इति स्वीकर्तव्यः। अस्मिन् अवसरे टी रेमाण्ड् महोदयानाम् आशयः स्मर्तव्यः। तद्यथा शिक्षा विकासस्य तादृशः क्रमः येन व्यक्तिः क्रमशः भिन्नभिन्नप्रकारेण भौतिकसामाजिकाध्यात्मिकवातावरणानुकूला भवितुम् आत्मानं नियोजयति। अत्र किं वदन्ति एते, शिक्षा विकासस्य क्रमः अस्ति, अर्थात शिक्षा के द्वारा शिक्षा विकास का वह क्रम है जिसके द्वारा व्यक्ति क्रमशः भिन्न भिन्न अवस्थाओं में भौतिक, सामाजिक, आध्यात्मिक वातावरण इत्यादि वातावरण के अनुकूल अपने को उस प्रकार बनाता है। वो कहीं जंगल में है तो जंगल की तरह वह अपना व्यवहार करेगा, वो किसी सिटी में रहता है तो सिटी की तरह हर प्रकार से भौगोलिक, सामाजिक, किसी समाज में है, अकेला है तो कैसे व्यवहार करेगा, और समूह के साथ है, क्लास में है या इतस्ततः है तो किस प्रकार वह व्यवहार करेगा, वहाँ अपने को कैसे नियोजन करेगा, कैसे जोड़ेगा। तो यही सब ये किसके अंतर्गत आता है, यही शिक्षा का व्यापक अर्थ है। व्यक्ति स्वीय व्यावसायिक, पारिवारिक, मित्रता, विवाह, पितृत्व, मनोरंजन यात्रादि द्वारा शिक्षिता भवति। केवलं विद्यालयं गत्वा न व्यक्तिः शिक्षिता भवति, अपितु एभिः माध्यमैः अपि शिक्षितः भवति। स्वीय व्यावसायिक यत् किमपि व्यवसायं करोति ततः अपि सा किमपि किमपि शिक्षां स्वीकरोति, तथा च पारिवारिक, परिवारे अपि सा शिक्षां स्वीकरोति। मित्रता, मित्रेषु कथं व्यवहारं वा परस्परं वार्ताकरणेन, विवाह यत् तस्य भार्या भवति सापि किमपि किमपि शिक्षयति, पितृत्व, मनोरंजन यात्रादि द्वारा इत्यादिकं वयं मया यदुक्तं यदि किमपि वयं कुर्मः जन्मादारभ्य मृत्युपर्यन्तं किमपि यद् वयं कुर्मः तद् किमपि किमपि वयं किमपि शिक्षयामः, पठामः, शिक्षां स्वीकुर्मः। तत्रैव प्रोफेसर् डम्बिल् वदति यत् शिक्षायाः व्यापकार्थे ते सर्वे प्रभावाः अन्तर्भवन्ति ये हि व्यक्तिं जन्मनः आरभ्य मृत्युपर्यन्तं प्रभावयन्ति। अत्रैव इदमेव मया उक्तं पूर्वं कि जन्मादारभ्य मृत्युपर्यन्तं यद् वयं कुर्मः तदेव शिक्षा, सा एव शिक्षा। ठीक है, तो प्रोफेसर डम्बिल भी यही कहते हैं कि शिक्षा का व्यापक अर्थ में हम उसको लेंगे जो हमारे जीवन को जन्म से लेकर मृत्यु पर्यंत तक जो भी क्रियाएं, जो भी चीज़ें हमें प्रभाव उत्पन्न करती हैं, हमारे ऊपर हमारा परिवर्तन करती रहती है या कुछ ना कुछ हम नया सीखते रहते हैं, वो सारी शिक्षा के अंतर्गत आते हैं। तो आपने शिक्षा का शब्दार्थ और शिक्षा का व्यापकार्थ देखा। इस प्रकार एवं वक्तुं शक्नुमः यत् शिक्षा तादृशी प्रक्रिया वर्तते यया प्रक्रिया, इसको यथा को यया कर देना, मनुष्यस्य जन्मजात शक्तीनां स्वाभाविकः सामंजस्यपूर्णः विकासः भवति। ठीक है, तो इस प्रकार हमने देखा। अब देखिए शिक्षाया संकुचितार्थः, विद्यालये प्रदीयमाना शिक्षा इति अवधेयम। संकुचितार्थ लेंगे, संकुचित केवल हम अगर विद्यालय में जो दी जाने वाली शिक्षा है, ये विद्यालय में हम जो भी क्रिया करते हैं केवल वही शिक्षा के अंतर्गत आए तो यह तो हमारा संकुचित सोच है या संकुचित अर्थ है शिक्षा का। विद्यालय में केवल यह संकुचित है, केवल निम्न मात्र एक पहलू है या एक बिंदु है शिक्षा का।
तो पश्यन्तु विद्यालये प्रदीयमाना शिक्षा इति अवधेयम् अस्याः अभिप्रायः यत् बालकः निश्चितनियोजनानुसारं निश्चितसमयानुगुणं निश्चितपाठ्यक्रमानुसारं निश्चितवधिमाश्रित्य अर्थात् अत्र सर्वं निश्चितं भवति। कः शिक्षकः कदा आगमिष्यति, तत्र किं पाठयति, किं पाठयिष्यति, पुस्तकस्य नाम किं, प्रकरणस्य नाम किं, कति कियत् वयं पठिष्यामः, कियत् कुतः आरम्भणीयम् इति सर्वं तत्र समयः निश्चितः भवति। किं 40 निमेषात्मकम् एव तत्र अध्यापकः एकः अध्यापकः पाठयिष्यति इति सर्वं कक्षायामेव उपवेशनीयम्, अत्र प्रथमपङ्क्तौ एव उपवेष्टव्यम् इत्यादिकं सर्वं तत्र निश्चितं भवति। वयं तत् स्वविचाराणामपि तादृशं विनिमयं न कर्तुं शक्नुमः। यद् शिक्षकः यद् वदति तत् ध्यानेन श्रोतव्यं भवति इत्यादिकं सर्वं तत्र शिक्षकाधारेण वयं तत्र कुर्मः। वयं स्वतन्त्री भूत्वा तत्र कार्यं न कुर्मः। अस्तु, एवं रूपेण शिक्षायाः संकुचितार्थः वर्तते। अत्र सर्वमपि पूर्वयोजनानुगुणं भवति। यद् वयं पठामः पाठयोजनानुगुणं वयं पठामः या पठिष्यामः पाठयामः, तत्सर्वं किं भवति, यद् लिखितं पाठयोजनायां तदेव वयं पठामः। अन्यत् किमपि न गन्तव्यम्, अन्यत् कुत्रापि न गन्तव्यं, किमपि अन्यत् न वक्तव्यम् इति सर्वं कुत्र भवति, विद्यालये। अतः विद्यालये या शिक्षा दीयते सा संकुचिता शिक्षा। तस्य अर्थः, शिक्षायाः अर्थः संकुचितार्थः सः, विद्यालये या शिक्षा दीयते। एवं अत्र कस्मिन्नपि निर्धारितविषये सीमिता भवति। अत्र विषयस्य निर्धारणं पूर्वमेव भवति। वयम् अनायासेन विषयस्य निर्धारणं न कुर्मः। पूर्वं किं भवति, समयसारणी भवति, अत्र किं किम् अस्ति, किं पठनीयं किं न पठनीयं, कदा पठनीयम् इति सर्वम्। अतः अस्तु इति शिक्षायाः संकुचितार्थः अस्ति। अनन्तरं संकुचितार्थं स्पष्टयितुं जेएल् मेकेन्जी महोदयः वदति, संकुचितार्थे शिक्षायाः अभिप्रायः अस्माकं शक्तीनां विकासायै चेतनापूर्वकं कृतं कार्यं कोऽपि प्रयासो वा भवितुम् अर्हति। तत्र विद्यालये वयं अस्माकं आत्मनि किं भवति, जन्मादारभ्य वयं वदामः गॉड गिफ्ट इति। तो यस्य कस्यापि किमपि कौशलं भवत्येव, तस्य कृते मञ्चस्य आवश्यकता भवति। देखिए, हर किसी के अंतर्गत कोई ना कोई कौशल अवश्यमेव होता है। कोई लेखन कौशल में शुद्ध होता है, कोई वाचन कौशल में, कोई भाषण कौशल में, कोई चित्रकारी में। इस प्रकार अन्य कौशलों में हर व्यक्ति के अंतर्गत एक निहित शक्ति होती है, अंतर्निहित शक्ति होती है, अंतर्निहित कौशल होता है। वो जो हमें पहले से मिला होता है, बस हमें उस शक्ति को, उस कौशल को, उस हमारी जो क्या है स्किल है, उसको हमें दिखाने के लिए, उसको प्रस्तुत करने के लिए एक मंच की, एक समय की, एक उस माहौल की आवश्यकता होती है। तो विद्यालय वही है, एक छात्र के अंतर्गत जो निहित शक्ति है उनका विकास करना, उस चेतना का विकास करना ही क्या है, विद्यालय का काम है। विद्यालय इसीलिए विद्यालय की महत्ता है हमारे जीवन में। शिक्षायाः विश्लेषणार्थः उपरि शिक्षायाः शाब्दिकार्थः व्यापकार्थः संकुचितार्थः इति विषये चर्चा कृता अस्ति। तमेवार्थं प्रतिपादयन् विश्लेषयति तर्कपूर्णप्रणाल्यां तद्यथा शिक्षायाः अर्थः विद्यालये प्रदीयमानज्ञाने सीमितो न भवेत्। अर्थात् विद्यालयपर्यन्तमेव शिक्षा सीमिता नास्ति, परं जन्मकालादारभ्य मृत्युपर्यन्तं प्रचल्यमाना क्रिया भवति। मया पूर्वमेव उक्तं, सर्वं यत् लिखितमस्ति भवन्तः तत्र ध्यानेन लिखन्तु। किम अस्ति परीक्षायाम् एवमेव लेखनीयमस्ति। किम् अत्यधिकं विस्तारेणापि न लेखनीयं। ये मुख्यबिन्दवः सन्ति तानेव बिन्दून् लिखन्तु सम्यक्तया, क्रमरूपेण। तत्र हैडिङ्ग् इत्यादिकं सर्वं शीर्षकं दत्वा एवं लिखन्ति चेत् भवतां सम्यक् परीक्षा भविष्यति। अस्तु, एवं रूपेण लिखन्तु परीक्षायां। मया एवं विचारयित्वा यत् यूट्यूब् मध्ये कस्यापि शिक्षाशास्त्री इति पाठ्यक्रमस्य वीडियो इत्यादिकं न सन्ति। अतः मया विचारितं यत् वयं यदा शिक्षाशास्त्रे प्रथमवर्षे आसन् तदा महत् कष्टम् अनुभूतं। यतोहि पाठ्यक्रमस्य कृते पुस्तकानि निर्धारितानि न सन्ति, कुतः पठनीयं, कुतः परीक्षायाः सम्यक्तया सज्जता करणीया। तथापि एतावत् नास्ति। भवन्तः वयं सर्वेपि
दीर्घबालकाः इदानीं चिन्तनं कृत्वापि लेखितुं शक्नुमः, तथापि किमपि भवति एकं, यदि अस्माकं पार्श्वे रिफ़रेन्स् भवति वा उत आधारं भवति एकं, तर्हि वयं स्वचिन्तनं कर्तुम् अग्रे प्रभवामः। अतः आधाररूपेण उत हिण्ट् इति वदामः चेत्, हिण्ट् इति रूपेण अत्र मया एवं नोट्स् इत्यादिकं लिखित्वा अत्र मया प्रस्तूयते। अतः भवन्तः एवं लिखित्वा एवं अस्य नोट् इत्यादि एतानि यद् मया लिखितानि नोट् इत्यादिकं तानि किं कुर्वन्तु, दृष्ट्वा स्वविचारम् अग्रे अपि कुर्वन्तु, भवन्तः कर्तुं शक्नुमः इति मे विश्वासः। एवं रूपेण कुर्वन्तु। अस्माभिरपि एवमेव कृतं, तथापि मया अत्र लिखित्वा पीपीटी माध्यमेन प्रस्तूयते। एवं प्रकारेण भवन्तः परीक्षायां लेखितुं शक्नुमः। अस्तु, तर्हि पीडी पाठकमहोदय अस्मिन् विषये वदन्ति, यथा महर्षिकणादा पिपीलिकाता शिक्षां प्राप्नोति स्म, तथैव मनुष्याः कदापि यत्र कुत्रापि यस्मात् कस्मादपि शिक्षां प्राप्नोति। मया उक्तमेव, शिक्षा केवलं विद्यालये न अर्जयति, अर्जनं कुर्मः वयं। यत्र कुत्रापि गच्छामः, आपणे वा गच्छामः, तत्र कथं किमर्थं कथं कस्मिन् कस्य कृते किं वक्तव्यम् इत्यादिकं यद् व्यवहारं कुर्मः, सापि शिक्षा। यथा कणाद ऋषिः पिपीलिकातः चीटी से उन्होंने कुछ शिक्षा प्राप्त की थी। इस प्रकार शिक्षाया विश्लेषणार्थः वयं दृष्टवन्तः। अनन्तरम् अस्ति शिक्षाया वास्तविक अर्थः। शिक्षाया वास्तविक अर्थः सर्वांगीण विकासः। मया पूर्वमेव उक्तं यत् शिक्षायाः महत्त्वपूर्णम् उद्देश्यम् अस्ति बालकस्य सर्वांगीण विकासः। सर्वांगीण विकासो नाम सामाजिक, आध्यात्मिक, शारीरिक, बौद्धिक, मानसिक इत्यादयः ये विकासाः भवन्ति, तेषां विकासः करणीयम् इति शिक्षायाः अर्थः, वास्तविक अर्थः। अस्माकं जन्मजातशक्तीनाम्, अस्माकं आत्मनि यदस्ति, या शक्ति नीता अस्ति, तस्याः शक्तेः जागरणं करणीयं भवति इति शिक्षायाः मुख्यम् उद्देश्यम् अस्ति। तदेव विद्यालये एवमेव भवति न, अध्यापकः पाठयन्ति, पुनः प्रश्नं कुर्वन्ति, कः जानाति इति सर्वं, कः अग्रे पठिष्यति इत्यादिकं, तत्र अस्माकम् उत्साहवर्धनं भवति। तत्र वयम् अस्माकम् आत्मनि यदस्ति तद् वयं प्रकटनं कुर्मः। तस्य शिक्षाया अस्य शिक्षा इत्यस्य एजुकेशन् इति शब्दस्य अयमेव अर्थः, बहिरानयनम्, अन्तर्निहितशक्तीनां बहिरानयनम् इति एजुकेशन् शब्दस्य अर्थमेव उक्तमस्ति। अस्तु, अर्थात् शिक्षा तादृशी एका प्रक्रिया भवति यया मनुष्यस्य जन्मजातशक्तीनां स्वाभाविकः सामञ्जस्यपूर्णविकासस्य प्रस्फुटितः भवति। सामञ्जस्यपूर्ण स्वाभाविक यद् अस्ति अस्माकं स्वाभाविक शक्तिरेव उच्यते, सा स्वाभाविकी शक्ति अस्माकं भवति, समेषां भवति। तस्य कृते मञ्चस्य, मया उक्तं मञ्चस्य आवश्यकता भवति। तद् मञ्चं सम्यक्तया वा सम्यक् भवति विद्यालयं। विद्यालये बहवः किं पक्षाः भवन्ति, तत्र वयं क्रीडापक्षः इत्यपि भवति वा सर्वत्र तत्र वयं स्पर्धासु भागं स्वीकुर्मश्चत्र भाषणस्पर्धा, लेखनस्पर्धा वा स्फूर्तिस्पर्धा, यत्किमपि तद् भवति, तत्र समेषां पक्षाणां तत्र किं भवति, परीक्षा भवति, समेषां पक्षाणां तत्र अवलोकनं भवति, पाठनं भवति। अतः वयं स्वकौशलं दृष्ट्वा इतस्ततः गन्तुं शक्नुमः। अस्तु, अपि च तस्य वैयक्तिकतायाः पूर्णविकासः भवति, अपि च वातावरणेन सह सामञ्जस्यं स्थापयितुमलं भवति। तस्य कर्तव्योत्तरदायित्वं निर्वोढुं साहाय्यं करोति। पुनः तस्य व्यवहार, विचार, आचार, दृष्टिकोणानां परिवर्तने सम्प्रेरयतेन समाजस्य, देशस्य च विश्वपरिवारस्य निहितम् अस्ति। भवन्तः जानन्त्येव, यदि विश्वस्य, देशस्य वा विकासः अपेक्षते चेत् किं करणीयं, तत्र शिक्षा सम्यक् स्यात्। यतोहि वयं पठितवन्तः, इतिहासमध्ये वयं पठामः, आङ्ग्लैः आक्रमणं कृतम् अस्माकम् उपरि। तर्हि ते किं कृतवन्तः, सर्वप्रथमम् अस्माकं यानि गुरुकुलानि आसन् तेषाम् उपरि आक्रमणं कृतवन्तः। यतोहि अस्माकं भारतीयानां या शिक्षा आसीत् सा एव मूला, यस्य कस्यापि देशस्य शिक्षा एव मूला भवति। यदि शिक्षाया वयं छेदनं कुर्मः वा भेदनं कुर्मः चेत् तस्य देशस्य स्वयमेव छेदनं भेदनं, देशः नष्टः स्वयमेव भवति। अतः शिक्षा एव
देशस्य विकासाय महत्त्वपूर्णमस्ति इति वयं जानीमः। अतःस्तु सम्यक्तया भवन्तः पठन्तु, स्वध्यानं पठने ददतु। एवं रूपेण अस्माभिः अत्र दर्शनसमाजशास्त्रयोः परिप्रेक्ष्ये शिक्षा इत्यस्मिन् प्रश्नपत्रे शिक्षायाः अर्थः वयं पश्यामः। अग्रे यदा वयं श्वपरिभाषाः पठिष्यामश्चेत् तथा सम्यक्तया शिक्षायाः अवधारणा, शिक्षायाः अर्थः कः अस्ति इति इतोपि भवतां मनसि सम्यक्तया तस्य किं भविष्यति, सम्यक्तया स्पष्टं भविष्यति भवताम्। अस्तु, तर्हि भवन्तः सम्यक्तया पठन्तु। परीक्षायां कृते यत् मया लिखितं तत् भवतां सहाय्यं करिष्यति इति मे विश्वासः। मुझे दोस्तों विश्वास है कि आप लोग यह जो मैंने वीडियो निर्माण कर रहा हूँ यह आपके लिए लाभप्रद होगा, आपको हिंट मिलेगी और आप कुछ अपने से कर सकेंगे, कुछ लिख पाएंगे, कुछ वीडियो के माध्यम से समझ पाएंगे। यही मेरा एक वो है। मैं भी शिक्षा शास्त्र का ही छात्र हूँ, तो मैंने यह खुद अनुभव किया कि हमें यह इन वीडियो की आवश्यकता है। कई छात्र होते हैं जो पढ़ने में अपने से लिख सकते हैं, ठीक है, परंतु उनको भी एक हिंट की, उनको भी एक संदर्भ की आवश्यकता पड़ती है। हम किस प्रकार लिखें, क्या लिखें। अवश्यमेव एक पढ़ने वाले छात्र को इस बात की चिंता अवश्यमेव होती है कि हम किस प्रकार अच्छा कर सकते हैं। उसको एक चाहिए होता है कि कोई हमें थोड़ा बता दे, कोई मार्गदर्शन कर दे। तो इस चीज़ को आप इस प्रकार ले सकते हैं कि एक थोड़ा सा अपने भाव हम कैसे लिख सकते हैं, क्या कर सकते हैं, कैसे हम अपने उत्तरों को अच्छे से प्रकार से लिख सकते हैं। तो मैं भी कोशिश कर रहा हूँ अच्छा से अच्छा हो सके, अच्छे से अच्छा आपको दे सकूँ इस इन वीडियो के माध्यम से। दोस्तों, आप सभी लोग जो भी आपके पास तक यह वीडियो पहुँचती है, तो आप लोग जो भी केंद्रीय संस्कृत विश्वविद्यालय किसी भी परिसर से कोई भी बीएड कर रहा है, शिक्षा शास्त्री कर रहा है, तो उससे अवश्य में वह यह वीडियो भेजे। उसको अवश्य में वह लाभ मिलना चाहिए, या हर किसी के लिए लाभप्रद हो, यही मेरी कामना है। सभी को नमस्ते, महादेव अस्तु, धन्यवादः।